आदिदेव आदिदेवनमस्तुभ्यम् प्रसीद मम भास्कर दिवाकर नमस्तुभ्यम् प्रभाकर नमोऽस्तु ते सप्ताश्वरथमारूढम् प्रचण्डम् कश्यपात्मजम् श्वेतपद्मधरम् देवम् तम् सूर्यम् प्रणमाम्यहम् लोहितम् रथमारूढम् सर्वलोकपितामहम् महापापः रन्देवम् तम् सूर्यम् प्रणमाम्यहम् त्रैगुण्यम् च महासूरम् ब्रह्मविष्णुमहेश्वरम् महापापः रन्देवम् तम् सूर्यम् प्रणमाम्यहम् बृंहितम् तेजसाम् पुण्यम् वायुराकाशमेव च प्रभुम् च सर्वलोकानाम् तम् सूर्यम् प्रणमाम्यहम् बन्धूकपुष्पसङ्काशम् हारकुण्डलभूषितम् एकचक्रधरम् देवम् तम् सूर्यम् प्रणमाम्यहम् तम् सूर्यम् लोककर्तारम् महातेजःप्रदीपनम् महापापह रम् देवम् तम् सूर्यम् प्रणमाम्यहः तम् सूर्यम् जगताम्नाथम् ज्ञानप्राकाश्यमोक्षदम् महापापहरम् देवम् तम् सूर्यम् प्रणमाम्यहम् सूर्याष्टकम् पठे नित्यम् ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रम् दरिद्रोधनवान् भवेत् आमिषम् मधुपानम् च यः करोति रवेद्दिने सप्तजन्म भवेद्रोगी जन्म जन्मदरिद्रता जन्म स्त्रीतैलमधुमांसानि एत्यजन्ति रवेर्दिने नव्याधिशोकदारिद्र्यम् सूर्यलोकम् च गच्छति इति सूर्याष्टकम्